हनुमान श्रीपदो वायुपुत्रो रुद्रो नघोजरः अमृत्य वीर वीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुण शूरो वीरो निधिपतिर्मुनिः पिंगाक्षो वरदो वाग्मी सीता शोक विनाशकः शिव सर्वपरो व्यक्तो व्यक्ता व्यक्तो धराधरः पिंगकेश पिंगरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो राम भक्तः कल्याण प्रकृतिस्थिरः विश्वंभरो विश्वमूर्तिर् विश्वाकारश्च विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः प्लवंगमः कपिश्रेष्ठो ज्येष्ठो विद्यावनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सुखो यजः अञ्जनासूनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवस्वर्मर्हलोको जनो लोकस्तपो व्ययः सत्यमोकारगम्यश्च प्रणवो व्यापको मलः शिवो धर्म प्रतिष्ठाता रामेष्ठ फल्गुण प्रियः गोष्पदी कृतवाराशी पूर्ण कामो धरापतिः रक्षोग्न पुण्डरीकाक्ष शरणागत वत्सलः जानकी प्राणदाता च रक्ष प्राणापहारकः पूर्ण सत्व पीतवासा दिवाकर समप्रभः द्रोणहर्ता शक्तिनेता शक्ति राक्षसमारकः रक्षोग्नो रामदूतश्च शाकिनी जीवहारकः भुभुक्कारः तारातिर् गर्व पर्वत वेदनः हेतुर्मान् प्रांशु बीजं च विश्वभर्ता जगद्गुरुः जगत्त्राता जगन्नाथो जगदीशो जनेश्वरः जगत्पिता हरिश्रीशो गरुडस्मय भञ्जनः पार्थध्वजो वायुपुत्रो अमितपुच्छो मितप्रभः ब्रह्मपुच्छ परब्रह्म पुच्छो रामेष्ट एव च सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पसायी चिरंजीवी प्रसन्नश्च सदाशिवः सन्मति सद्गतिर्भुक्ति मुक्तिदकीर्तिदायकः कीर्ति कीर्तिपदश्चैव समुद्र श्रीपदशिवः उददिक्रमणो देवः संसार भयनाशनः वार्दिबन्धन कृद्विश्व जेता विश्व प्रतिष्ठितः लंकारिः कालपुरुषो लंकेशगृह भञ्जनः भूता वासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामदूतः कृष्णश्च लंका प्रासाद भञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ता च मूर्तिग्रह ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहतराक्षसः समीर तनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिः जगत्पावनपावनः देवेशोचितरोधश्च रामभक्तिविधायकः ध्याता ध्येयो नभः साक्षी चेतश्चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषण प्रियः शूरो पिप्पलाश्रय सिद्धिदः सुहृत् सिद्धाश्रयः कालः कालभक्षक भर्जितः लंकेश निधनस्थायी लंकादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च
कालागृह प्रलयांतकः कपिलः कपिशः पुण्य राशिर्द्वादश राशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादि निवारकः लक्ष्मण प्राणदाता च सीता जीवन हेतुकः रामधेयो ऋषिकेशो विष्णु भक्तो जटीबली देवारिदर्पहा होता कर्ता हर्ता जगत प्रभुः नगर ग्राम पालश्च शुद्धो बुद्धो निरंतरः निरंजनो निर्विकल्पो गुणातीतो भयंकरः हनुमान्शत दुराराध्यः तपस्साध्यो मरेश्वरः जानकी घन शोकोत्थ तापहर्ता परात्परः वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलंका विदाहकः पुच्छबद्धो यातुधानो यातुधानरिपुप्रियः छायापहारि भूतेशो लोकेशः सद्गतिप्रदः प्लवंगमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकंपि विश्वेश पुरुहूतः पुरंदरः अग्निर्विभावसुर्भास्वान् यमो निरृतिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यो शनैश्चरः राहुकेतुर्मरुद्धोता धाता हर्ता समीरजः मशकीकृत देवारिः दैत्यारिर्मधुसूदनः कामः कपि कामपालः कपिलो विश्वजीवनः भागीरथीपदाम्भोजः सेतुबन्ध विशारदः स्वाहा स्वधाः विकव्यम् हव्यकव्य प्रकाशकः स्वप्रकाशो महावीरो लघुश्चामित विक्रमः प्रणिनोडी न गतिमान् सद्गतिस्पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपाप्मानिष्कलङ्कश्च महान् महदहङ्कृतिः खं वायुः पृथिवीयप वह्निर्दिक्काल एव च क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च केचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्यो गीथश्च वेदवेदाङ्गपारगः प्रतिग्रामस्थितः साध्य स्फूर्तिदाता गुणाकरः नक्षत्रमालिभूतात्मा सुरभिकल्पपादपः चिन्तामणिर्गुणनिधिः प्रजापतिर्नुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् शार्वरीपतिः किलिकिल्यारवत्रस्त भूतप्रेत पिशाचकः ऋणत्रयः रः सूक्ष्मः स्थूलः सर्वगतः पुमान् अपस्मारः रस्मर्ते श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारः प्रजाद्वारो मोक्षद्वारं कपि